श्रीगणेश प्रातः प्रातः स्मरामि गणनाथ मनाथ बंधु सिंदूरपूर परिशोभित गंडयुग्मम् उद्दंड विघ्न परिखंडन चंडदंडम् आखंडलादिसुरनायक वृंदवंदयम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथ मनाथ बंधु सिंदूरपूर परिशोभित गंडयुग्मम् उद्दंड विघ्न परिखंडन चंडदंडम् आखंडलादिसुरनायक वृंदवंदयम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथ मनाथ बंधु सिंदूरपूर परिशोभित गंडयुग्मम् उद्दंड विघ्न परिखंडन चंडदंडम् आखंडलादिसुरनायक वृंदवंदयम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथ मनाथ बंधु सिंदूरपूर परिशोभित गंडयुग्मम् उद्दंड विघ्न परिखंडन चंडदंडम् आखंडलादिसुरनायक वृंदवंदयम्
प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम्
अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उत्तण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उत्तण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उत्तण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्।
प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितगण्डयुग्मम् उत्तण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवन्दवन्दयम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिरं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्।